ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यम् अथ प्रथमोऽध्यायः। सच्चिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तम् अनुपेतम् पेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽवनेन्दुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नेमिषे शूतमाशीनमाभिवाद्य महामतीं कथामृतरसास्वाद कुशलः सौनको ब्रवीत। सौनक उवाच अज्ञानध्वान्तविध्वंसकोटिशूरसम्प्रभ सूताख्या हि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धतो महान् मायामोहनिरासश्च वैष्णवे क्रियते कथम्। इह घोरे कलौ प्रायो जीवाश्च सुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवे श्रेयः पावनां च पावनं कृष्णप्राप्तिकरं शश्वतसाधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रियक्षति गुरुः प्रीतो वैकुण्ठं योगी दुर्लभम्। सूत उवाच प्रीतिः शौनक चित्ते ते हयतोः वचमि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्तियोगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदाहं ते अभिधास्यामि सावधानतया शृणुः। कालव्यालमुखग्रासत्रासनिर्णाशहेतवे श्रीमद्भागवतं शास्त्रं कलोकीरेण भाषितं। ये तस्मादपरमं किञ्चन मनः शुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वेव देवास्तात्र समागमन्। शुकं नत्वा वदनं सर्वेष्वकार्यः कुशलाः सुराः कथा सुधा प्रयच्छस्वः गृहीत्वेव सुधामिमाम्। एवमिन्द्रमयै जाते सुधाराज्ञ प्रपीयतां प्रापस्यामौ वयं सर्वे श्रीमद्भागवतामृतं। क्वा सुधा क्वा कथा लोके क्वा काचः क्वा मणिर्महान् ब्रह्मरातो विचार्येवं तदा देवाञ्जहासः। अभक्तास्ताश्च विज्ञाय न ददौ सा कथामृतं। श्रीमद्भागवती वार्ता शुराणामपि दुर्लभा राज्ञयो मोक्षं तथा वीक्षयः पुरा धातापि विस्मिताः। सत्यलोके तुलां बध्वा तोलयात साधनान्यजः लघूनान्यानि जातानि गौरवेण इदं महत्। तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठना शृण्वात् साधयो वैकुण्ठं फलदायकं। सप्ताहेन श्रुतं चेतत् सर्वथा मुक्तिदायकं। सनकादयैः पुरा प्रोक्तं नारदाय दयापरे। यद्यपि ब्रह्मसम्बन्धा श्रुतमेतत् सुरर्षिणा सप्ताहश्रवणविधिः कुमारैस्तस्य भाषितः। सौनक उवाच लोकविग्रहस्य मुक्तस्य नारदस्यास्थिरस्य च विधि श्रवे कुतः प्रीतिः संयोगः कुत्र ते सः। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं शुकेन मम यत् प्रोक्तं रहा शिष्यं विचार्य च। एकदा हि विशालायां चत्वारः ऋषयो मलाः सत्यसङ्गार्थं समायाता ददृशुस्तत्र नारदं। कुमार उवाचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तान्तरो भवान् त्वरितां गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्य चित्तो असि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नो चित्तं वद कारणं। नारद उवाच अहं तु पृथ्वीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इत्यस्य तथा। नापश्यं कुत्रचिक्षरं मनसन्तोषकारकं कलिनाधर्ममित्रेण धरेयं बाधिताधुना। सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरणीणो जीवा वकारः कूटभाषिणः मन्दः सुमन्दमतयोः मन्द भाग्या हृपदुताः पाखण्डनरताः सन्तो विरक्ताः सपरिग्रहाः। तरुणी प्रभुता गेहे श्यालको बुद्धिदायकः कन्या विक्रीणौ लोभात् दम्पतीनां च गलगनं
आश्रमा यवने रुद्रस्तीर्थानि शरतस्तथा देवतायतनान्यत्र दुष्टे नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदा वा नल्ले नाद्य साधनम भस्मतां गतम् अट्टशूला जनपदा शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलेरदोषान् पर्यटन नवनीमहं यामनं तटं मापन्नो यत्र लीला हरेरभूत् तत्ताश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वरा एका तु तरुणी तत्र निषण्णः खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निश्वान्तव चेतनौ श्रुशुषन्ति प्रबोधन्ति रुदति च तयो पुरा दश दिक्षु निरीक्षन्ति रक्षितारं निजम वपु विजयामाना शतस्त्रीर्बोधयामाना मुहुर्मुहुः दृष्ट्वा दूराद् गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोथिता बाला विहाला च ब्रवीद्वजः बालोवाच भो साधौ क्षणं तिष्ठ मश्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा घरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्येयं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच काशितं का विमौ चेमा नार्यः का पद्मलोचना वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरीति ख्याता इमो मे तनयो मतो ज्ञानवैराग्यनामानो कालयोगेन जर्जरो गङ्गापि न च मे श्रियः सेविताया सुरैरपि इदानीं शृणु मदवार्तां सच्चित्तस्त्वत्तपोधन वार्तां मे वितताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडेशाहं वृद्धिं कर्णाटके गता क्वचिन् महाराष्ट्रे गुर्जरनिर्जनतां गता तत्र घोरकलेर्योगात् पाखण्डिताङ्गका दुर्बलाहं चिरं जाता पुत्राभ्यां सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणी जाताहं युवती सम्यक् प्रेष्टरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतो मे क्लिशीयतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातो तेन दुःखेन दुःखिता शाहं तु तरुणिः कस्मात् सुतो वृद्धा विमौ कुता त्रयाणां सहचरित्वादवहि परित्यं कुतः स्थितं घटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानां विस्मयाविष्टमानसा वद योगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मानि पश्यामि सर्वमेतत् वान्नघै नाविषादस्य त्वया कार्यो हरीशं ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यं मुचे मुनीश्वरः नारद उवाच शृणुष्वावहिता बाले युगो वयं दारुणी कलि तेन लुप्त्वा सदाचारो योगमार्गस्तपांसि च जना अघासुरयन्ति शाठ्यदुष्कर्मकारिणा इह सन्तो विषिदन्ति प्रहस्यन्ति हय साधवा धत्ते धैर्यं तु यो धीमानसः धीरः पंडितो अथवा अस्पर्शिह्यान् अवलोकेयेयं शेषभारकरीधरा वर्षे वर्षे क्रमान् जाता मङ्गलं नापि दृश्यते न त्वामपि सुते शाकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नवा धन्यं वृन्दावनं तेन भक्तिनित्याति यत्र च अत्रेमहो ग्राहका भावान् जरामापि मुञ्चतः कियञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते अनयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो हयशुचिकलि प्रवृत्ते तु कलौ
सर्वसारः कुतगतो महान् करुणापरेण हरिणाप्यधर्मः कथयमीक्ष्यते इमं मे संशयं चिन्धीः त्वद्वचः शुकितास्म्यहम्। नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कश्मलं ते गमिष्यति। यदा मुकुन्दो भगवान् क्षमां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायतः सर्वसाधनबाधकः। दृष्टो दिग्विजयैराज्ञयः दीनशरणं गतः न मया मारिणा वयं सारंगा इव सारभुक्। यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात्। एकाकारं कलिं दृष्ट्वा सावसारनिरशं विष्णुरात स्थापितवान् कलिजानं सुखाय च। कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पदार्थः संस्थिता भूमौ बीजहीनास्तुषा यथा। विप्रेर भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथासारस्ततो गतः। अत्युग्र भूरि कर्मणो नास्तिकारोरवोज्जनः ते अपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः। कामक्रोध महालोभात् तृष्णा व्याकुलचेतसः ते अपि तिष्ठन्ति तपसि तपः सारस्ततो गतः। मनश्चायाललोभाददम्भात् पाखण्डसंश्रयात् शास्त्रानभ्यासनाश्चैव ध्यानयोगफलं गतं। पंडितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादेन दक्षा अदक्षा मुक्तिसाधने। नाहि वैष्णवता कुत्र संप्रदायः पुरासरः एवं प्रलीयतां प्राप्तो वस्तुसारः स्थले स्थले। अयं तु युगधर्मो हि वर्तते कस्य दूषणम्। अततस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तदवचनं श्रुत्वा विस्मयं परमं गतः। भक्तिरुचे वचो भूयः सूर्यतां तक्षशौनकः। भक्तिरुवाच सुरसे त्वं हि धन्यो असि मद्भाग्येन समागतः। साधूनां दर्शनं लोके सर्वसिद्धिकरं परम्। जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकल्यया ध्रुवपदमपि यातो यत्र पातो ध्रुवो अयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। ओम स्वस्ति श्री पद्मपुराणे उत्तराखंडे श्रीमद्भागवतमहात्म्ये भक्ति नारद समागमो नाम प्रथमाध्यायः। श्री नारायण प्रणमस्तु। ओम।